नारायणाय स्वाहा ओम माधवाय स्वाहा ओम गोविंदाय नमः प्रक्षाल्य ओम केशवाय स्वाहा ओम नारायणाय स्वाहा ओम माधवाय स्वाहा ओम गोविंदाय नमः ओम आत्म्यास्तं प्रक्षाल्य ओम केशवाय स्वाहा ओम नारायणाय स्वाहा ओम माधवाय स्वाहा ओम गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः वृषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः निरुद्धाय नमः पुरुषोत्तमाय नमः दोक्षदाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः संकल्प श्रीकृष्ण परब्रह्मणे नमो नमः మీరిద్దరు అక్షతలు ముత్తిష్టందు భూత విజాజాహాయతే భూమివారకాహాయ తేషాం విరోధేన బ్రహ్మకర్మ సమారభే వాసం చూసి మీ భార్య ఎడమ చేతిపై నుంచి వెనుక अतः प्राणानायम्य प्राणायाम ओम भूः ओम भुवः ओम स्वः ओम महः ओम जनः ओम तपः ओम सत्यम् ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम आपो ज्योतिरसोमृतं ब्रह्मभूर्भुवस्सु वरोम् यजमानस्य उपात्त दुर्दक्षेद्वारा श्री परमेश्वर प्रीत्यर्थं शिवशंभोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्थे श्वेतवराहकल्पे वैवश्रुतं नन्दरे कलियुगे प्रथमवादे जम्बूद्वीपे भरतवृषे भारतखण्डे मेरोर्दक्षिणभागे श्रीशैलस्य ईशान्यप्रदेशे कृष्णागोदावर्योर्मध्यप्रदेशे श्रीविजयराजराजेश्वरी देवतासन्निधौ अस्मिन् वर्तमानव्यावहारिकचान्द्रमाणेन प्रभवादि षष्ठी संवत्सराणां मध्ये स्वस्तिश्रीशोभकृत्नाम संवत्सरे उत्तरायणे शिशिर ऋतु फाल्गुनमासे शुक्लपक्षे पौर्णम्यां शुभपुण्यतिथौ शुभवादरयुक्तायां शुभनक्षत्रे शुभयोगे शुभकरणा एवं गुणविशेषणविशिष्टायामस्यां शुभतिथौ श्रीमान् श्रीमतगोत्रोद्भवस्य भृगुगोत्रोद्भवस्य वासुदेवानन्दगिरिस्वामिनः सम्पूर्ण आरोग्यता प्रसिद्ध्यर्थं श्रीमान् श्रीमतगोत्रोद्भवस्य बलिसेट्लगोत्रोद्भवस्य श्रीनिवासराव नामदेस्य कल्याणी नाम्याः देवी दीक्षिता नाम्याः संतोष बालाजी नामदेस्य श्री बालाजी फूड्स व्यापाराभिवृद्ध्यर्थं शानिकुलगोत्रोद्भवस्य मुरली मोहन नामदेस्य विजयलक्ष्मी नाम्याः हरिप्रसाद पृथ्वी नाम्याः लिटिल वरद व्यापार दिनदिनाभिवृद्ध्यर्थं ममानुकूलम् अस्माकं कुटुम्बानां क्षेमस्थैर्य धैर्य वीर्य विजयाभयाय आरोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाम्य मोक्ष चतुर्विधफलपुरुषार्थसिद्ध्यर्थं श्री विजयराजराजेश्वरी देवतानुग्रहसिद्ध्यर्थं श्री गोमहादेवतानुग्रहसिद्ध्यर्थं गोदेवताभ्यो नमः షోడశోపచార పూజాం కర్ష్యే అక్కడ గోపాదాల దగ్గర వేసి నమస్కారం सर्वे सप्तद्वीपावसुन्धरा ऋग्वेदोऽथैजुर्वेदः सामवेदोऽक्षतर्मणः अङ्गैश्चैताः सर्वे कलशाम्बुसमाश्रिताः आकलशे एषु धावति पवित्रे परिषिध्यते उक्थैर्यज्ञेषु वर्धते आपो वा इदं सर्वं विश्वाभूतान्यापः प्राणावा आपः पशव आपोन्नमापो मृतमापः सम्राडापो विराडापः स्वराडापश्चन्दागुह्यापो ज्योतिगुष्यापो यजोगुष्यापः सत्यमापः सर्वा देवता आपो भूर्भुवस्तु पराप ओम पुष्पाणि गंगे जयमुने कृष्णे गोदावरी सरस्वती नर्मदे सिन्धु कावेर्यौ जलेऽस्मिन् सन्निधिं कुरु अथ कलशोदकेन पूजा द्रव्याणि सम्प्रोक्ष देवं सम्प्रोक्ष गोपैन
దేవం సంప్రోక్ష ఆత్మానంద సంప్రోక్ష మీ పైన చదువుకోండి. अपवित्र पवित्रो वा सर्वावस्थांगतो विवाह स्मरेत् पुंडरीकाक्षं सभाख्याभ्यन्तरश्चिः पुंडरीकाक्ष पुंडरीकाक्ष पुंडरीकाक्षाय नमः। आदौ निर्विघ्नेन प्रथमाप्त्यर्थं श्रीमन्महागणाधिपति पूजां करिष्ये। अक्षतः गणानां त्वा गणपतिं हवामहे कविं कवीनां संश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिस्सीदसादनम्। ओं श्री महागणाधिपति देवताभ्यो नमः। सर्वोपचारार्थे जलगन्धपुष्पाक्षताञ्जलिं समर्पयामि। प्रार्थनापूर्वक नमस्कारान् समर्पयामि। मनसुलो गणपतिं स्मरिंचुकोनि अन्नं ध्यानं समर्पयामि। आवाहयामि आसनं समर्पयामि। नवरत्नखचित हेमसिंहासनार्थे अक्षतान् समर्पयामि। ओं पादयोः पाद्यं पाद्यं समर्पयामि। हस्तेषु अर्घ्यमर्घ्यं समर्पयामि। मुखे शुद्धाचमनीयं समर्पयामि। स्नपयामि स्नानम् आरभेत्। आपोहिष्ठामयो भुवस्तान ऊर्जे तथातनः महेरणाय चक्षते यो पश्यवतमूर्धस्तस्य भाजयते हनः उषतीरिव मातरः तस्मा अरङ्गमामभोजस्त्यक्षयाय जिन्वथ आपो जनयता जनः। श्री गोदेवताभ्यो नमः। शुद्धोदकस्नानं समर्पयामि। स्नानान्तरं शुद्धाचमनीयं समर्पयामि। ओं गन्धद्वारान्दुरादर्शां नित्यपुष्टाङ्गरेशिनी ईश्वरीकुं सर्वभूतानां तामिहोपक्पये श्रियं। श्री गोदेवताभ्यो नमः। हरिद्राचूर्णं समर्पयामि। गन्धं समर्पयामि। गन्धस्योपरिलङ्करणार्थं कुङ्कुमं समर्पयामि। गन्धस्योपरिलङ्करणार्थं कुङ्कुमान् समर्पयामि। अक्षतः ओं अभिवस्त्राचवदनान्यर्षाविदेनो सुदुगा पूजमानः। अक्षतः अभिवस्त्राचवदनान्यर्षाविदेनो सुदुगा पूजमानः। अभिचन्द्रावर्तवेनो हिरण्याभ्यश्वान् रत्नो देवदोमः। श्रीगोदेवताभ्यो नमः। वस्त्रयुग्मं समर्पयामि। यज्ञोपवीतं वरं पवित्रं प्रजापतेर्यस्साजं प्रस्ताद् आयुष्यमग्रं प्रतिबन्धशुभ्रं यज्ञोपवीतं बलमस्तु तेजः। श्रीगोदेवताभ्यो नमः। यज्ञोपवीतार्थ्यक्षतान् समर्पयामि। तस्मै प्रजापतिः पुरुरूपा इहस्युरिन्द्राय पूर्वीर्षशो दुहानाः इन्द्रो यज्वने पृणते च चक्षत्युपेददाति नश्वं मुजायति भूजो भूजो रयिमिदस्य वर्धयन्न भिन्ने खिल्येनि ददाति देवजुं नतानशन्ति नतभाति तस्करो नासा आमामित्रो व्यथिरात दर्शति देवाक्षयाभिर्यजदिद्ददाति चज्जोगित्ताभिः सजदे गोपतिः सह नता अर्वा रेणुककाटो अश्नुतेन संस्कृतत्रमुपयन्दिता अभि उरुगायमभयं दस्यता अनुगावो मत्यस्य विचरन्ति यज्वनः। ओं वनस्पत्युर्भवेत् दिव्यैनानागन्धैश्चय्यतः आग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। ओं धूर्वसि धूर्वधूर्वन्दं धूर्वदयोऽस्मान् धूर्वदितं धूर्वयं वयं धूर्वामः। श्रीगोदेवताभ्यो नमः। धूपमाग्रापयामि। साक्षात् प्रत्यक्षदीपं दर्शयामि। धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि। नैवेद्यं निवेदयामि। ओं हिरण्यपात्रं मधु पूर्णं ददाति मधुव्योधानेति एकदा ब्रह्मण उपहरति एकदैव यजमान आदित्येजो ददाति साम्राज्यं भोज्यं स्वाराज्यं वैराज्यं पारमेश्चकुं राज्यं महाराज्यमाधिपत्यमजं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोस्तुते। श्रीगोदेवताभ्यो नमः। आनन्दकर्पूर दिव्यमङ्गलनीराजनं दर्शयामि। तानि तानि प्रणश्यन्ति प्रदक्षिणं पदे पदे पुण्योऽहं पुण्यकर्माहं पुण्यात्मा पुण्यसम्भवः त्राहि
मां कृपया देवाचरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष श्रीगोदेवताभ्यो नमः मनः प्रदक्षिण नमस्कारान् समर्पयामि भक्तिहीनं परमेश्वरी यत्पूजितं मया देवी परिपूर्णं तदस्तु मे मया ध्यानावानादिषोडशोपचारपूज्या च भगवती प्रीता प्रसन्ना वरदा भवतु एतत् फलं श्रीगोदेवतार्पणमस्तु अక్కడ కాళ్ళ దగ్గర स्वभावाद करोमि यद्यत् सकलं परस्मै नारायणाय समर्पयामि तलपैन अनिरुद्धाय नमः पुरुषोत्तमाय नमः लोकक्षदाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमो नमः प्राणानाम्या ॐ भूः ॐ भुवः ॐ स्वः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ आपो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवः स्वरो चेतुशुभ्रं अक्षतलु पुष्पाలు यजमानस्य उपात्त दुर्तक्षेद्वारा श्री परमेश्वर प्रीत्यर्थं शिवशंभूराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्थे श्वेतवराहगन्धे वैवश्रुतं नन्दरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भारतखण्डे मेरोर्दक्षिणभागे श्रीशैलस्य ईशान्यप्रदेशे कृष्णा गोदावरियोर् मध्यप्रदेशे श्रीविजयराजराजेश्वरी देवता सन्निधौ श्री विजयलक्ष्मी देवता सन्निधौ अस्मिन् वर्तमान व्यावहारिकतान्त्रमानेन प्रभवादि षष्ठी संवत्सराणां मध्ये स्वस्ति श्रीशोभकृत्नां संवत्सरे उत्तरायणे श्रीनिवासराव नामधेयस्य धर्मपत्नी कल्याणी नाम्न्याः देवी दीक्षिता चंदना नाम्न्याः संतोष बालाजी नामधेयस्य श्री बालाजी फूड्स व्यापाराभिधिनधिनाभिवृद्ध्यर्थं श्री बालाजी स्वीट्स व्यापाराभिधिनधिनाभिवृद्ध्यर्थं सानिकुलगोत्रोद्भवस्य मुरली मोहन नामधेयस्य विजयलक्ष्मी नाम्न्याः हरिप्रसाद पृथ्वी नाम्न्याः लिटिल वरन व्यापाराभिधिनधिनाभिवृद्ध्यर्थं श्रीमान श्रीमदगोत्रोद्भवस्य निडुमालगोत्रोद्भवस्य सांबशिवराव नामधेयस्य सुकन्या नाम्न्याः काव्या नाम्न्याः गौतम नामधेयस्य कुटुम्बसमेतस्य चिरकुणोलगोत्रोद्भवस्य श्रीनिवास नामधेयस्य रजिता नाम्न्याः उपेन्द्रचन्द्रचौधरी नामधेयस्य जयचन्द्रचौधरी नाम्न्याः कुटुम्बसमेतस्य धनञ्जय गोत्रोद्भवस्य गंगराजो नामधेयस्य लैलावती नाम्न्याः कुटुम्बसमेतस्य
चन्दकुलगोत्रोद्भवस्य उपेन्द्ररावनामधेयस्य लक्ष्मीपार्वतीनाम्न्या च कुटुम्बसमेतस्य बुधुनकुलगोत्रोद्भवस्य वीरवेङ्कटसत्यनारायणनामधेयस्य सत्यकुमारीनाम्न्या च कुटुम्बसमेतस्य मूलकुलगोत्रोद्भवस्य वेङ्कटहनुमन्तरावनामधेयस्य च कुटुम्बसमेतस्य मारेल्लगोत्रोद्भवस्य श्रीनिवासशेट्टीनामधेयस्य श्रीवाणीनाम्न्या च कुटुम्बसमेतस्य मध्यकुलगोत्रोद्भवस्य जगदीशबाबुनामधेयस्य वसुन्धरादेवीनाम्न्या च कुटुम्बसमेतस्य मिथुनकुलगोत्रोद्भवस्य वेङ्कटेश्वररावनामधेयस्य देविकाराणीनाम्न्या च कुटुम्बसमेतस्य ग्रन्थिशीलगोत्रोद्भवस्य गणेशकुमारनामधेयस्य जयभारतीनाम्न्या च कुटुम्बसमेतस्य पमिडिपल्लगोत्रोद्भवस्य रमेशबाबुनामधेयस्य वेङ्कटरमणानाम्न्या च कुटुम्बसमेतस्य अनङ्कुलगोत्रोद्भवस्य दुर्गाचन्द्रशेखरनामधेयस्य अलवेलमङ्गम्मानाम्न्या च कुटुम्बसमेतस्य दासनोल्लगोत्रोद्भवस्य रामशेषय्यनामधेयस्य वेङ्कटरत्नम्नाम्न्याः राणीनाम्न्याः रमेशज्योतिनाम्न्या च कुटुम्बसमेतस्य देशट्लगोत्रोद्भवस्य श्रीनिवासरावनामधेयस्य दुर्गाभवानीनाम्न्या च कुटुम्बसमेतस्य धनञ्जयगोत्रोद्भवस्य किरण्नामधेयस्य विन्ध्यापूर्णिमानाम्न्या च कुटुम्बसमेतस्य पैडिपालगोत्रोद्भवस्य मोहन्नागमल्लेश्वररावनाम्न्याः शिरीषानाम्न्याः च कुटुम्बसमेतस्य पेपालगोत्रोद्भवस्य किरण्बाबुनामधेयस्य भवानीनाम्न्या च कुटुम्बसमेतस्य कामशेट्लगोत्रोद्भवस्य कुशनाथगुप्तानामधेयस्य शैलजानाम्न्या च कुटुम्बसमेतस्य पमिडिपल्लगोत्रोद्भवस्य श्रीधरनामधेयस्य लक्ष्मीतुलसीनाम्न्या च कुटुम्बसमेतस्य धनञ्जयगोत्रोद्भवस्य रामराजुनामधेयस्य रतिदेवीनाम्न्या च कुटुम्बसमेतस्य अनङ्कुलगोत्रोद्भवस्य साईकृष्णानामधेयस्य लक्ष्मीनाम्न्या च कुटुम्बसमेतस्य अनङ्कुलगोत्रोद्भवस्य वेङ्कटरत्नम्नाम्न्या च कुटुम्बसमेतस्य धनञ्जयगोत्रोद्भवस्य रामराजुनाम्न्याः रतिदेवीनाम्न्या च कुटुम्बसमेतस्य धनञ्जयगोत्रोद्भवस्य आदित्यानामधेयस्य सञ्जनानाम्न्या च कुटुम्बसमेतस्य चन्दकुलगोत्रोद्भवस्य वेङ्कटेश्वरलुनामधेयस्य प्रेमकृष्णानामधेयस्य लक्ष्मी अलेख्यानाम्न्या च कुटुम्बसमेतस्य नागलगोत्रोद्भवस्य रामबाबुनामधेयस्य ललितानाम्न्याः देवश्रीनाम्न्या च कुटुम्बसमेतस्य ग्रन्थिशिलगोत्रोद्भवस्य चिरञ्जीविनामधेयस्य सावित्रम्मानाम्न्या च कुटुम्बसमेतस्य पस्पुनोलगोत्रोद्भवस्य सायसन्दीपनामधेयस्य रोहिणीनाम्न्या च कुटुम्बसमेतस्य पमिडिपल्लगोत्रोद्भवस्य मोहन्नागमल्लेश्वररावनामधेयस्य शिरीषानाम्न्याः भव्यश्रीनाम्न्याः मोहितनामधेयस्य कुटुम्बसमेतस्य वीरवाकुलगोत्रोद्भवस्य श्रीनिवासरावनामधेयस्य अरुणभानुनाम्न्या च कुटुम्बसमेतस्य पमिडिपल्लगोत्रोद्भवस्य रमेशबाबुनामधेयस्य वेङ्कटरमणानाम्न्या च कुटुम्बसमेतस्य पोगुनोलगोत्रोद्भवस्य षण्मुखानामधेयस्य कुटुम्बसमेतस्य पेपालगोत्रोद्भवस्य किरण्बाबुनामधेयस्य भवानीनाम्न्या च कुटुम्बसमेतस्य नागुलगोत्रोद्भवस्य कोटेश्वरवरप्रसादनामधेयस्य नागसत्यवाणीनाम्न्या च कुटुम्बसमेतस्य कोडिगोत्रोद्भवस्य गौरीनाम्न्याः अभिषेकनामधेयस्य अभिनन्नाम्न्या च कुटुम्बसमेतस्य इनकालगोत्रोद्भवस्य श्याम अनिरुद्धनामधेयस्य कुटुम्बसमेतस्य पिप्पलगोत्रोद्भवस्य राजशेखरनामधेयस्य प्रियाङ्कानाम्न्या च कुटुम्बसमेतस्य चन्दनोलगोत्रोद्भवस्य नागेश्वररावनामधेयस्य ललितालक्ष्मीनाम्न्या च कुटुम्बसमेतस्य चन्दनोलगोत्रोद्भवस्य वेङ्कटपुन्नारावनामधेयस्य सत्यवाणीनाम्न्या च कुटुम्बसमेतस्य पच्चन्दलगोत्रोद्भवस्य वेङ्कटाप्पारावनामधेयस्य निर्मलानाम्न्याः जयश्रीनाम्न्याः हेमनागधृतीनाम्न्या च कुटुम्बसमेतस्य चन्दनालगोत्रोद्भवस्य सुभाषचन्द्रबोसनामधेयस्य नागलीला उक्थैर्यज्ञेषु वर्धते आपो वा इदं सर्वं विश्वभूतान्यापप्राणा वा आपशव आपोन्नमापो मृतमापः सम्राडापो विराडापस्वराडापश्चन्दागुष्यापो ज्योतिगुष्यापो यजोगुष्यापः सत्यमापः सर्वा देवता आपो भूर्भुवस्वराप ॐ पुष्पाणि तिप्पण्डि गंगे जयमुने कृष्णे गोदावरी सरस्वती नर्मदे तुंदुकावेरी जौजलेस्मिन् सन्निधिं कुरु अथ कलशोदकेन पूजाद्रव्याणि संप्रोक्ष पूजा सामग्री पైన నీళ్ళు చల్లండి దేవం సంప్రోక్ష గణపతి పైన ఆత్మానం చ సంప్రోక్ష మీ పైన చల్లుకోండి अपवित्र पवित्रो वा सर्वावस्थांगदोऽपि वा स्मरेत् पुण्डरीकाक्षं सभाख्याभ्यन्तरशुचिः पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्षाय नमः अक्षत तीసుకోండి आदौ निर्विघ्नेन प्रथमाप्यर्थं श्रीमन्महागणाधिपति पूजां करिष्ये पुष्पाणि गणानान्त्वा गणपतिं हवामहे कविं कवीनां पमश्रवस्तं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिस्येदतातनं पादयोः पाद्यं पाद्यं समर्पयामि हस्तेषु अर्घ्यमर्घ्यं समर्पयामि मुखे शुद्धाचमनीयं समर्पयामि स्नापयामि स्नानम् आरभेत् चलतु उंडन्
आपोहिष्ठामयो भुवस्तान ऊर्जे दधातनः महेरणाय जक्षते यो शिवतमोरसस्तस्य भाजयते हनः उषतीरिव मातरः तस्मा अरङ्गमामवोजस्य क्षयाय जिन्मथ आपो जनयता जनः ॐ श्रीमहागणाधिपतिदेवताभ्यो नमः शुद्धोदकस्नानं समर्पयामि स्नानान्तरं शुद्धाचमनीयं समर्पयामि अक्षतलु पुष्पाలు తీసుకుంటాం ఓం అభివస్త్ర సువచనాన్యర్షాభిధేనో సుదుగా పూజమానః అభిచంద్రావర్తవేనో హిరణ్యాభ్యశ్వాన్ రథినో దేవతోమ ఓం శ్రీ విజయ గణపతి దేవతాభ్యో నమః వస్త్రయుగ్మం సమర్పయామి అక్కడ పెట్టి నమస్కారం చేసుకోండి పుష్పాలు తీసుకుందాం यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यस्साजं पुरस्तात् आयुष्यमग्रं प्रतिमञ्जशुभ्रं यज्ञोपवीतं बलमस्तु तेजः श्रीमहागणाधिपतिदेवताभ्यो नमः यज्ञोपवीतार्थे पुष्पानि समर्पयामि ఒక పుష్పం తీసుకొని గంధంలో ముంచి అక్కడ పెట్టేసేయండి గంధద్వారా అందురాదర్శాం నిత్యపుష్టాంకరీషిణీం ఈశ్వరేకం సర్వభూతానాం తామిహోపక్వయే శ్రియం కుంకుమలో श्रीमहागणाधिपतिदेवताभ्यो नमः गंधं समर्पयामि गंधस्योपरलंकरणार्थं कुंकुमं समर्पयामि अक्षतలు తీసుకోండి కుంకుమ పెట్టారు आयनेते परायने दूर्वारोहन्तु पुष्पिणीः हृदाश्च पुण्डरीकानि समुद्रस्य ग्रहा इमे श्रीमहागणाधिपतिदेवताभ्यो नमः अक्षतानि समर्पयामि पुष्पैः पूजयामि पुष्पाలు తీసుకొని మహాగణపతయే నమః అనుకుంటూ పెడుతుంది ओं महागणपतये नमः ओं सुमुखाय नमः ओं एकदन्ताय नमः ओं कपालये नमः ओं गजाननाय नमः ओं गणाध्यक्षाय नमः विघ्नराजाय नमः ओं दौमतुराय नमः ओं सुराध्यक्षाय नमः ओं पञ्चहस्ताय नमः ओं पार्वतीनन्दनाय नमः ओं शिवप्रियाय नमः ओं शीघ्रकारिणे नमः ओं कैलासवासिने नमः ओं कवचिने नमः ओं कठोराय नमः ओं वनस्पत्युर्भवे दिव्यैनानागन्धैस्संयुतः आग्रयस्तर्वदेवानां धूपोऽयं प्रतिगृह्यतां श्रीमहागणाधिपतिदेवताभ्यो नमः धूपमाग्रापयामि दीपानि చూపించండి साक्षात् प्रत्यक्षदीपं दर्शयामि धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि नैवेद्यं అరటిపళ్ళు ఒక రెండు సంత్రాలు అరటిపళ్ళు ప్రోక్షణ చేయండి వాటిపైన ओं भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सत्यं त्वत्तेन परिचिञ्चामि अमृतमस्तमृतोपस्तरणमसि చూపించండి 5 సార్లు ओं प्राणाय स्वाहा ओं अपानाय स्वाहा ओं ज्ञानाय स्वाहा ओं दानाय स्वाहा ओं समानाय स्वाहा ओं परब्रह्मणे स्वाहा मध्ये मध्ये पानीयं समर्पयामि మళ్ళీ ప్రోక్షణ చేయండి పాదాల దగ్గర अस्तौ प्रक्षालयामि पादौ प्रक्षालयामि ओं भोगीफलैस्सकर्पूरैर्नागवल्लीदलैर्तं मुक्ताचूर्णसमायुक्तं ताम्बूलं प्रतिगृह्यतां श्रीमहागणाधिपतिदेवताभ्यो नमः ताम्बूलं समर्पयामि ओं धन्यपात्रं मधु पूर्णं ददाति मतव्योधानेति एकदा ब्रह्मणोपहरति एकदैव यजमानादिपत्यमयम् ओं श्रीमहागणाधिपतिदेवताभ्यो नमः आनन्दकर्पूरदिव्यमङ्गलनीराजनं दर्शयामि नीराजनान्ते शुद्धाचमनीयं समर्पयामि नमस्करोमि रक्षानि धारयामि जय बोलो गणेश महाराज की जय माहं पुण्यात्मा पुण्यसम्भवः त्राहि मां कृपया देवा शरणागतवत्सल अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष गणाधिप श्रीमहागणाधिपतिदेवताभ्यो नमः आत्मप्रदक्षिण नमस्कारान् समर्पयामि వేసేసి నమస్కారం చేసుకో మళ్ళీ అక్షరాలు తీసుకుని కొద్దిగా చెప్పండి మంత్రహీనం క్రియాహీనం భక్తిహీనం గణాధిప యత్పూజితం మయా దేవ పరిపూర్ణం తదస్తు మే అనయా ధ్యానావానాదిషోడశోపచార పూజ్యా చ భగవతా సుప్రీతా సుప్రసన్నా వరదా భవతు ఏతత్ఫలం శ్రీ విఘ్నేశ్వరార్పణమస్తు చేతిలో కొన్ని నీళ్ళు తీసుకొని నీళ్ళు కింద వదిలిపెట్టేసి అక్షతలు అక్కడ వేసి నమస్కారం చేసుకోండి మీరు పోయండి అక్షతలు అక్కడ వేసేసి చేతిలో నీళ్ళు పోయండి అక్షతలు అక్కడ వేసి నమస్కారం చేసుకోండి హనాకం మహిమానస్సందే యత్ర పూర్వేదాధ్యాస్సంది దేవాః
श्रीमहागणाधिपतये नमः। यथास्थानं प्रवेशयामि शोभनार्थे पुनरागमनाय च। पुण्डरीकाक्षं सबाह्याभ्यन्तरशुचिः पुण्डरीकाक्षाय नमः। आजम्यास्तं प्रक्षाल्यां केशवाय स्वाहा। ॐ नारायणाय स्वाहा। ॐ माधवाय स्वाहा। ॐ गोविन्दाय नमः। विष्णवे नमः। मधुसूदनाय नमः। त्रिविक्रमाय नमः। वामनाय नमः। श्रीधराय नमः। वृजिकेशाय नमः। पद्मनाभाय नमः। दामोदराय नमः। संकर्षणाय नमः। वासुदेवाय नमः। प्रद्युम्नाय नमः। निरुद्धाय नमः। पुरुषोत्तमाय नमः। दोक्षजाय नमः। नारसिंहाय नमः। अच्युताय नमः। जनार्दनाय नमः। उपेन्द्राय नमः। हरये नमः। श्रीकृष्णाय नमः। श्रीकृष्णपरब्रह्मणे नमो नमः। उत्तिष्ठन्तु भूतपिशाचाः एते भूमिपराकाः एतेषां विरोधेन ब्रह्मकर्मसमारभे। अतः प्राणानायम्य ॐ भूः ॐ भुवः ॐ स्वः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ आपो ज्योतिरसोऽमृतं ब्रह्मभूर्भुवः सुवरो। यजमानस्य उपात्तदुर्तक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थं शिवशम्भुराज्ञया प्रवृत्तमानस्याद्य ब्रह्मणः द्वितीयपरार्थे श्वेतपराकल्पे वैवस्वतं मन्दिरे कलयुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भारतखण्डे मेरोर्दक्षिणभागे श्रीशैलस्य ईशान्यप्रदेशे कृष्णागोदावरयोर्मध्यप्रदेशे श्रीविजयलक्ष्मीदेवतासन्निधौ अस्मिन् वर्तमानव्यावहारिकचाद्रमानेन प्रभवादिषष्टिसंवत्सराणां मध्ये स्वस्ति श्रीशोभकृत्नाम संवत्सरे उत्तरायणे शिशिरऋतौ फाल्गुनमासे शुक्लपक्षे पौर्णम्यां शुभपण्डितौ शुभवादरयुक्तायां शुभनक्षत्रे शुभयोगे शुभकरण एवं गुणविशेषणविशिष्टायामस्यां शुभदितौ श्रीमान् श्रीमतगोत्रोद्भवस्य भृगुगोत्रोद्भवस्य वासुदेवानन्दकृत्स्वार्णः सम्पूर्ण आरोग्यदावलसिद्ध्यर्थम् कलशस्य मुखे विष्णुकण्डे रुद्रस्माश्रितः मूले तत्रस्थो ब्रह्मा मध्ये मातृगणा स्मृताः कुक्षौ तु सागराः सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदोऽथ यजुर्वेदः सामवेदोक्षतर्वणः अङ्गैश्च देताः सर्वे कलशां समाश्रिताः गङ्गे च यमुने कृष्णे गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु अथ कलशोदकेन पूजाद्रव्याणि सम्प्रोक्ष देवं सम्प्रोक्ष आत्मानं च सम्प्रोक्ष अक्षतः ओं ह्रीङ्काराजनगर्भितां नलसिकां सौक्लीङ्करां बिभ्रतीं सौवर्णां वरदारिणीं वरसुधां दौतां त्रिनेत्रोज्ज्वलां वन्दे पुस्तकपाशमङ्कुशधरां षड्भुजितामुज्ज्वलां स्वां गौरीं त्रिपुरात्परात्पलकरां श्रीचक्रसञ्चारिणीं ओं श्रीविजयलक्ष्मीदेवताभ्यो नमः। ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि नवरत्नखचितहेमसिंहासनार्थे अक्षतान् समर्पयामि पादयोः पाद्यं समर्पयामि हस्तेषु अर्घ्यमर्घ्यं समर्पयामि मुखे शुद्धाचमनीयं समर्पयामि स्नापयामि स्नानम् आरभेत्। ओं आपोहिष्ठामयो भुवस्तान ऊर्जे तथातनः महेरणाय तिक्षते यो षण्णो अस्तु द्विपदे षण्चतुष्पदे ओं शान्ति शान्ति शान्तिः। ओं सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् सभूमिं विश्वतो भूत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदं सर्वं यद्भूतै यच्च भव्यम् उदामृतत्वस्येषानः यतन्नेनातिरोहति एतावानस्य महिमा अथोऽध्यायागुश्च पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदैः पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्मात् विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्छत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यं ग्रीष्म इद्मशरद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवा यद्यज्ञन्तन्वानाः अभद्नन् पुरुषं पशुं तैयज्ञं बर्हिषु प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अजजन्त साध्यारुषयश्च ये तस्माद्यज्ञात् सर्वहुतः सम्भृतं वृषदाज्यं पशुगुस्तागश्चक्रे वायुव्यान्
आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः रुचः सामानि जग्निरे छन्दागुंसि जग्निरे तस्मात् यजुस्तस्मादजायत तस्मादश्व अजायन्द मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णौ समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्राद् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहर चक्रः प्रविद्वान् प्रदिशश्चतस्रः त्वमेवं विद्वानमृत इह भवति नान्यः पन्था अजनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सदन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्ततादि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् त्वमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः तपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे ततब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टं मनीषाणाम् अमुं मनीषाणां सर्वं मनीषाणां तच्छय्योरावृणीमहे गाते यज्ञाय गाते यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रजां चन्द्रां हिरण्मयीं लक्ष्मीं च तवेदो महावः तां महावः च तवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानहम् अश्वपूर्वां रथमद्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्राञ्ज्वलन्तीं तृप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसाज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तराजाश्च बाह्या अलक्ष्मीः उपैतु मां देवतकः कीर्तिश्च मणिना सह प्रातर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुप्तिपासामलां ज्येष्ठामलक्ष्मीर्नाजयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्नुद मे गृहात् गन्धद्वारान् दुरादर्शां नित्यपुष्टां करीचिनीं
ईश्वरीगुं सर्वभूतानां तामिहोपक्वये श्रियं मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनागुं रूपमन्यस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासज मे कुले मातरं पद्ममालिनीम् आपश्यजन्तु स्निग्धानि चक्लीतवच मे गृहे निच देवीं मातरं श्रियं वासज मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मवावः आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वानविन्देयं पुरुषानहम् मन्दीं वैरोचनीं कर्मफले प्रयुक्तां दुर्गां देवीं शरणमहं प्रपद्ये सरसितरते नमः अग्ने त्वं पारयानभ्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूष्य पृथ्वी बहुला न उर्वी भवतु गायतनया जडय्योः विश्वामिनो दुर्गः जातवेदः सिन्धन्ननावादुरिदादिवर्षीये अग्ने अग्निमन्मनसा गृणानो ओस्माकं बोध्यमिदातनूनाम् पृतनाजितगुन्धमानमुग्रमग्निमुपेम परमाक्षतस्ताद तनः पर्षदति दुर्गानि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नौषिकवीक्षो अध्वरेषु शनाच्च होतानव्यस्तदत्सीं स्वाञ्च आग्ने तनुकं विप्रजस्वास्मभ्यञ्जनो भगवाजदुत्वा गोभ्रजुष्टमहितो निशक्तन्दवेन्द्रविष्णोरनुजञ्जरेम नागस्य पृष्ठमभितं वदानो वैष्णवीं लोकैकमादयन्त कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् ॐ भूमिर्भूम्नाद्योर्वरिणान्दाक्षं महित्वा उपस्ते देदेग्निमन्नागमन्नाध्यायादधे आयङ्गौ कृष्णयक्रमीरतन्मातरं पुनः पितरं च प्रयन्तु वः त्रिपुंशद्दामविराजदिवाक्पतङ्गाय निष्क्रिये प्रत्यस्य वहत्युभिः अस्य प्राणादपानत्यन्तश्चरतिरोचना जक्षन्महिषस्सुवः यत्त्वा क्रुद्धः परोपमन्युना च तवश्च सुकल्पमग्ने तस्तव पुनस्वोद्दीपयामसि यत्ते मन्युपरोक्तस्य पृथिवीमनुदध्मते आदित्या विश्वे तद्देवावदवच्च समाभरन् मेदिनी देवी वसुन्धरा स्याद्वसुधा देवी वासवी ब्रह्मवर्चसः पितॄणागश्रोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसूपरी सदने सत्यायने सीता समुद्रवती सावित्री हनो देवी मह्यङ्गी महोधरणी महोत्यतिष्ठत् शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रपत्नी व्यापिनी दरिज इह वायुमती जलशयनी श्रियन्धराजा दुष्यन्तो परिमेदिनी भूपरिरत्तङ्गाय विष्णुपत्नीं महीं देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभां धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् ोणामृतस्य गोपां पुण्यामस्याम् उपशृणोमि वादं महीं देवीं विष्णुपत्नीमधूर्यां प्रतीचीमेनाकुं हविषा यजामः श्रेधा विष्णुरुगायो विचक्रमे
महीं दिवः पृथिवीमन्तरिक्षं तच्छोनयतिष्ठव इच्छमानाः पुण्यपुष्प्लोकैयजमानाय गन्वतीं स्योर्ना पृथिवीभुवानक्षरा निवेशनी यच्छानशर्मदप्रथाः अतिथिर्देवा गन्धर्वा मनुष्याः पितरोऽसुरास्तेजागं सर्वभूतानां माता मेदिनी महता महिषा पित्री गायत्री जगत्युर्वी बहुला विश्वा भूता कतमाकाया सत्येत्यमृतेति वसिष्ठः इक्षुषालियवसस्य पदाध्ये पारिजातदर्शोभिदमूले स्वर्णरत्नमणिमण्डपमध्ये चिन्तयेत् सकललोकधरित्रीं श्यामां विचित्रां नवरत्नभूषितां चतुर्भुजां तुङ्गपयोदरान्विताम् इन्दीवराक्षीं नवजालिमञ्जरीं सुतं दधानं चरणं भजामहे तक्तुमिवदित उना पुनन्दो यत्र धीरा मनसा वाचमक्रदा अत्र सखा आजः सख्यानि जानते भद्रैषां लक्ष्मीर्निहिता दिवाजी ॐ शान्ति शान्ति शान्तिः यस्ते मन्यो विदद्वज्रसायकसः ओजः पुष्यति विश्वमानुजत् साख्यामदा समार्यन्त्वया आयुजा सहस्रतेन सहसा सहस्वदा मन्युरिन्द्रो मन्युरेवासते वा मन्युर्होता पर्णो जातपेदाः मन्युं विषैरते मानुषीर्या पाहिनो मन्यो तपसा सदोषाः अभीहि मन्यो तपसस्तवीयां तपसा युजाविजहिजस्रोनः अमित्रः वृत्रः दस्वहा दविद्वावसून्याफलात्पन्नाः त्वं हि मन्यो अभिभूत्योजात्वयं भूर्धामो अभिमातिशाः विश्वदर्शनिस्सहोत्सः आवानस्मात्सोजपृतमारुधेः अभागस्तन्नपरेतो अस्मितवक्रत्वादविजस्य प्रदेशः तन्वामन्यो अक्रदर्जिराहं वागनोर्पदतेयायमेहि अयं ते अस्म्युपमे सर्वान् प्रदेशीनस्सहुरे विश्वभाजः मन्यो वज्रन्नभिमामावहन्नापदत्योन्नृथभूज्जामे अभिप्रेदक्षिणनो भवमेधाः वृत्राणि जङ्घः बभूरि जुहोमि ते धरुणं मध्यो अग्रमुखामुपां दुःखतमा विभावः मन्यो सरथमारुचन्दो हर्षमानागो धृषितामरुत्वः दिक्मेशवायुधा संजिताना अभिप्रयन्तुमरो अग्निरोपाः अग्निरिपमन्योऽस्मिजितः सात्ववेनानीर्नस्तवरे हूत एधि अत्वायशत्रून् विभजस्ववेदोजो विमानो विमृदो नुदस्वा सहस्वमन्यो अभिमातिमस्मे रुजन् नृणन् प्रेहितत्रोन् उग्रन्दे पादो नन्वारुद्रे वशं नयत एकदत्वम् एको बहुनामतिमन्यवेदितो विषं विषैषुषचेतं जजाभि अकृत्तरत्वया आयुजा वजन्जुमन्दं घोषं विजयाय कृण्महे इजे शकृतिङ्ग इवानवक्त्रवो ओस्माकं मन्यो अधिपा भवेह प्रियं ते नाम सहुरे गृणीमसि विद्मातमुत्सय्यत बभूथा आभूत्यागहजामद्वराय कथहोऽभिपर्यभिभूत उत्तरम् तत्त्वानो मन्यो सह मेध्येति महाधनस्य पुरुहूत संसृजी सन्दृष्टं धनमुखयं समावृतमस्मभ्यं वरुणश्च मन्युः
श्रियं दधाना कृतजेषु शत्रवःपराजितादो अपनिलयन्तां धन्वना पिञ्जये मधन्वनानीत्रास्तमदो जयेम धनुष्यत्रोरवकामं कृणोतु धन्वनाः सर्वाः प्रदिशो जयेम आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमः प्रचोदयात् ॐ आपोषिष्ठामयोगभवत्तानभूर्ये दधातः महेरणाय चक्षुषे सोमश्रुतमूर्तस्तस्य भार्यते हनः पृथिवीव मातरः तस्मा अरङ्गनामभोजशिक्षया जजन्मथ आपोजनियदातनः श्रीदेवश्रीदेवाभ्यो नमः पञ्चामृतस्नानं समर्पयामि पञ्चामृतस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि ॐ रात्रिव्यक्षदायते पुरुत्रा देव्या अक्षभीः विश्वा अधिश्रियो ओधिता पूर्वप्र अमर्त्याधिपतो देव्यो उद्वदाः ज्योतिषा भादिते तमाः निरुस्वदारवस्कृतोषतं देव्या यति अपेदुहासते तमाः सानो अध्ययस्य भजं नितेजा मन्नविक्ष्महि वृक्षेण वदतिम्बजाः निग्रामासो अविक्षत निपद्वन्दो निपक्षिणाः निस्येनातच्चिदर्थिनाः यावजा वृक्षा अमृतैर्यवजस्ते नमोऽन्ये अथ नः सुतरा भव उपमावेऽपि शक्तमः कृष्णं यक्षमस्थिता उशरणे वजादय उपतेग इवाकरं वृणीष्वदुहिरद्दिवः रात्रिस्तो मन्नजिजुषे ॐ शान्तिः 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 ॐ अहं रुद्रेभ्यर्वरुभिश्चराम्यहमादित्यैरुतविश्वदेवैः अहं मित्रावरुणो भाभिभर्म्यहमिन्द्राग्नि अहमश्विनो अहं धूममाहं गट्टारब्धभूषणम् अहं दधा मित्रपिनं हविष्मदे रुप्राव्ये यजमानाय तन्वते अहं राष्ट्री सङ्गमनीवसूनां चिकितुषी प्रथमा जग्निजानां तां मां देवाव्यदुःपुरुत्रा भूरिक्तात्रा भूर्या वेदयन्ति मजातो अन्नमत्तिजो विपश्यति च प्राणितिजहीन् शृणोत्सुप्तम् अमन्दवो मान्दवो पक्षिजन्तिश्रुतिश्रुतश्रद्धिवन्दे एव तानि अहमेव स्वयमिदं वदामि तुष्टं देवेभिरुतमानुजेभिः यङ्गामयेतन्दमुग्रं कृणोमिदं ब्रह्मानन्दं ऋषिन्दं सुमेधा अहं रुद्राय धनुरावनोमि ब्रह्मद्विशेषरवे अन्तवा अहं जनाय समुखं कृणोम्यहं पृथिवी आविवेश अहं नुमे वितरमस्य मूर्धन्मयो निरप्व अन्तः समुद्रे ततो वितिष्ठे भुवनां नु विश्वोदामूं यां वश्वनुपस्पृजामि अहमेव वात इव प्रभां ज्ञानभमाना भुवनानि विश्वा परो दिवा पर एना पृथिव्यैतावती महिना सम्बभूव कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्
योजन प्रचोदयात् सत्यरुचिरवणीयां संतोषं संनाय स्वाहा ओम तनाय स्वाहा ओम ज्ञानाय स्वाहा इंद्राय स्वाहा ओम समनाय स्वाहा ओम धन्यवादं मधु ओम मदभ्यो रामेति एकदा ब्रह्मण उपहरति एकदैव यमानादित्यजोत्सारि साम्राज्यं भोज्यं द्वाराज्यं वैराज्यं पारमेष्टं राज्यं महाराज्यमाधिपत्यमयं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके विनारायणे नमोऽस्तुते श्रीजयलक्ष्मीदेवताभ्यो नमः आनन्दकर्पूरदिव्यं जलनीराजनं दर्शयामि नीराजनान्ते शुद्धाचमनीयं समर्पयामि नमस्करोमि रक्षाणि धारयामि हर नमः पार्वतीपतये हर हर महादेव हर ये एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति यो अग्निरायतनं वेद आयतनवान् भवति आपो वै अग्निरायतनम् आयतनवान् भवति ये एवं वेद यो अक्षुनां प्रतिष्ठितां वेद प्रत्येव तिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् श्रवणाय महाराजाय नमः ओम तद्ब्रह्मा ओम तद्वायु ओम तदात्मा ओम तत्सत्यं ओम तत्सर्वं ओम तद्गुरो नमः अन्तश्चरति भूतेषु भायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारस्त्वं इन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मस्त्वं प्रजापतिः त्वं ददावो ज्योतिरमृतं ब्रह्मभूर्भुवस्सुवरोम् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् मंत्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वरे परिपूर्णन्तस्तु मे अनया ध्यानाभानादिषोडशोपचार पूज्या जपकवती सुप्रीता प्रसन्ना वरदा भवतु तत्फलं श्री परमेश्वर परमेश्वरार्पणमस्तु सर्वेषां शान्तिः
శ్రీ శ్రీనివాస శేషశైలవాస శ్రీ వెంకటేశ శ్రీదేవి వంకకు చిరివిగా చూడకు అలమేలు మంగకు అరుగరానీయకు శ్రీదేవి వంకకు చిరివిగా చూడకు అలమేలు మంగకు అరుగరానీయకు ముద్దు సద్దులు శేషశైలవాస శ్రీ వెంకటేశ శయనించు మాయయ్య శ్రీ శ్రీనివాస శేషశైలవాస శ్రీ వెంకటేశ పట్టుపానుపు పైన పవళించున స్వామి భక్తుపానుపు పైన పవళించున స్వామి భక్తులందరూ కూడి ప్రస్తుతించి పాడ పట్టుపానుపు పైన పవళించున స్వామి భక్తులందరూ కూడి ప్రస్తుతించి పాడ చిరునగవులకుచు నిరంజనీమో చిరునగవులకుచు నిరంజనీమో తనివి తీరగాంచి తరించును మేము శేషశైలవాస శ్రీ వెంకటేశ శయనించు మాయయ్య శ్రీ శ్రీనివాస శేషశైలవాస శ్రీ వెంకటేశ పగడాలు తాపించు మా తల్లి లగ్గులకు నీరాజనం వెంపైన నీరాజనం భక్తి వెంపైన నీరాజనం యోగేంద్ర హృదయాల ప్రోగేటి మా తల్లి బాగైన అందలకు నీరాజనం బంగారు నీరాజనం భక్తి బంగారు నీరాజనం నెలదాటుడెందాన వలపు వీణల మీటు మా తల్లి గాజులకు నీరాజనం రాగాల నీరాజనం భక్తి తాళాల నీరాజనం మనుజాలి విలయాల తిమిరాల సమయంతో మా తల్లి నవ్వులకు నీరాజనం ముత్యాల నీరాజనం భక్తి ముత్యాల నీరాజనం చెక్కిళ్ళ కాంతితో కిక్కేసి అలరారు మా తల్లి ముంగురకు నీరాజనం రతనాల నీరాజనం భక్తి రతనాల నీరాజనం పసిబిడ్డలను చేసి ప్రజనెల్ల పాలించు మా తల్లి కుంకుమకు నీరాజనం అనురాగ నీరాజనం భక్తి కనురాగ నీరాజనం దహరాన కనిపించు ఇనబింబమనిపించు మా తల్లి కుంకుమకు నీరాజనం నిండైన నీరాజనం భక్తి మెండైన నీరాజనం